हरि ओं गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुं गङ्गाप्रवासे पुष्ण एतानि पुण्यतीर्थानि आरात्रिककाले भवन्तं विष्णोर्विष्णुर्विष्णुदेवने चैत्रकृष्णचतुर्दश्यां भृगुवासरशुभदे पूर्वभाद्रपदे कुम्भे श्रीचन्द्रमासि सुस्थिते मीने श्रीभास्करे प्रतः कुथुम्बीग्राममध्यगे महेशशर्मणो सत्त्वा ज्ञात्रा सुनीत्यात्मसत्कृता शुभं प्रारोषोलशुभ्रांसि माधव सुखदायकः पवनसदृशं स्वश्च किरणाच्च त्रायति यथा राघव सुखस्तृप्तात्मा लक्ष्मीनारायणात्मनि नीरजाख्या प्रियशोभा विभातु सर्वदा तथा गोळन्त्र गौतमगोत्री कैलासलोचनात्मकः दुर्गाप्रसादमासाद्य कनकेश्वर कृपया जगन्नाथो परं च श्री हरिहरात्मक प्रभु जय दाशरथी नारायण जयश्च मूलतः ईशान श्रीकर कैलासगोपी वासुदेवता कृष्ण विघ्नेश्वर नृसिंह घोराम भीमसेनदा महालक्ष्म्या सरस्वत्या चन्द्रमणिश्च रेखया नीलाराहसहेमश्च मातृगणश्च पितरः मातृकुलपितृवृन्द भरद्वाजीय गोत्रतो राधा वैदेयति पूज्या निर्वाणमालिश्च मुक्तया श्रीगणेशमतिभ्य च वैद्यसुवर्ण्यति प्रिया भरत कृष्णभीमिश्च अधुना मधु त्रिलोचना सुना पद्मावती कुन्तु सा वासन्ती च चञ्चला जगन्नाथ सरस्वत्या ऋषिकेशो सुरमया रजनीकान्तपितृणा मस्तु वैकुण्ठवसतिः सजीवानामपि नित्यं वृद्धिरस्तु धनजनैः कानकेशबुधेशाभ्य कोकुथन्दीश्वररूपिणः करिष्येऽहमभिषेक मारात्रिकं सुमङ्गलम्। हरि ओं। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। हरि ओं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विधानगम्यं वन्दे विष्णुं सर्वलोकैकं नीलाचलनिवासनित्य परमात्मने बलभद्रनाथाय नमो नमः। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्रनाथाय नमो नमः। ओम नमस्ते महामाय श्री विटेश्वर पूज्यते संगतकर महालक्ष्मी मस्तुते नमस्ते गरुडारूढे कोळासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी मस्तुते। ओम नमस्ते महादेवी ओम नमस्ते महादेवी नमो नारायणी नमो नमः। ओम या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्ते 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 नमो नमः। ओम या देवी सर्वभूतेषु कमलरूपेण संस्थिता नमस्ते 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 नमो नमः। ओम या देवी सर्वभूतेषु धूम्रवर्णा नमस्ते नमस्ते नमो नमः। ओम या देवी सर्वभूतेषु तारा देवी रूपेण संस्थिता नमस्ते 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 नमो नमः। ओम या देवी सर्वभूतेषु ओम मातंगी रूपेण संस्थिता नमस्ते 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 नमो नमः। ओम या देवी सर्वभूतेषु सर्व कल्याणकारक रूपेण नमस्ते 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 नमो नमः। ओम त्वमेव माता पिता त्वमेव त्वमेव बन्धुः त्वमेव त्वमेव विद्याद्रविणं त्वमेव त्वमेव सर्वं मम देव सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कस्तुभवदं नमो नमः। ॐ गम्भीरमहागर्भादामकं नृसिंहनिषणावधमुदुर्नमाम्य। ॐ नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं सर्वारोगमे मुक्तिमुख्यमामृतं नमो नमो दधिश्राय नमो नमः। ॐ नमः नमो दधिश्राय ॐ नमः नमो दधिश्राय। ॐ गम्भीरमहाविष्णुर्भवतामकं नृसिंहनिषणावधमुदुर्नमाम्य सत्त्वमित्यलक्ष्मीं नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे पितृपुरुषाः समागत्य पूजान्ते स्वपुण्यबलेन वैकुण्ठं प्रति गच्छन्तं श्रीगुरुचरणाभ्यां नमो नमः। ॐ श्रीगुरुचरणाय नमो नमः। ॐ विश्वगर्भाय नमो नमः। ॐ विश्वगर्भाय नमो नमः। ॐ विश्वगर्भाय नमो नमः। ॐ विश्वगर्भाय नमो नमः। सर्वेषां उदरं कृते भवतु, कोऽपि क्षुधातृषातो न भवतु, सर्वे सुखेन तिष्ठन्तु, धनधान्येन परिपूर्णमस्तु, सर्वेषां गृहेषु कनकधारावृष्टिर्भवतु, सर्वेषां शान्तिरूपक कनकधारावृष्टिर्भवतु, धनेन सह जीवनशान्ति यथा भवेत् सर्वेषां गृहेषु तथैव वरं देहि प्रभु। श्रीलक्ष्मीनारायणाभ्यां नमो नमः। श्रीगुरुचरणाभ्यां नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरुसाक्षी परं तस्मै श्री गुरवे नमो नमः। ओम आदिशंकराचार्य नमो नमः। गुरुदेवाय नमो नमः। परमगुरवे नमो नमः। ॐ धर्मराजाय नमो नमः। ॐ धर्मराजाय नमो नमः। ॐ धर्मराजाय नमो नमः। ॐ भृगुपतये नमो नमः। ॐ भृगुपतवे नमो नमः। ॐ मत्स्यनारायणाय नमो नमः। ॐ मत्स्यनारायणाय नमो नमः। ॐ परशुरामाय नमो नमः। ॐ परशुरामाय नमो नमः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं नवदोमदं नृसिंहमिषणाभद्रं मृत्युमूर्तिर्नमाम्यहम्। ॐ श्री सप्तमुख्य लक्ष्मीनृसिंहाभ्यां नमो नमः। यत् मया कृतं तत्सर्वं श्रीलक्ष्मीनृसिंहाय चरणेषु समर्पितमस्तु। ॐ श्रीलक्ष्मीनृसिंहाय नमो नमः। ॐ श्री नारायण नमस्ते रूढारूढे कुलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमस्तुते। श्रीकृष्ण गोविंद हरि मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। श्रीहरिनारायण नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमस्ते नमो नारायण नमो नमः। ॐ श्रीहरिनारायण नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे महालक्ष्मी नमस्ते। श्रीकृष्ण गोविंद हरि मुरारे हे नाथ नारायण नमो नमः।